हनुमत्स्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्त्रासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्च शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्त्रासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्च शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्त्रासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्च शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः
एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षौ सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षौ सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षौ सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा
तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः
तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामविरोधकः लोहितो लोहिताश्चक्षो सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः
भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधकः लोहितो लोहिताश्चक्षौ सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये चापमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुरारारा भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितक्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोक्यैर्स्तौति च धराश्रुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा